दत्तमस्ति। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। अस्तु, तत्र विषयः शब्दोत्पत्ति विषये मतत्रयम्। तस्मिन् विषये चर्चा चलति स्म। तत्र मतत्रयं जैनानाम् अनुवादः अणुतः उत्पत्तिः, तत्र ज्ञानस्य परिणतिः भवति इति केचन, वायोः परिणतः भवति इति शिक्षकाराणाम् एवं मतत्रयम् उक्त्वा प्रथमं तावत् वायोः परिणामः शब्दः इति शिक्षाकारमतं प्रतिपाद्य लब्धक्रियप्रयत्नेन वक्तुरिच्छानुवर्तिना स्थानेष्वप्यहतो वायु शब्दत्वं प्रतिपद्यते इति एका कारिका। तदनन्तरं पुनः तत्र इतोपि तस्य कारणसामर्थ्यात् प्रचयधर्मणः सन्निपातात् विभज्यन्ते प्रवृत्तिः मूर्तयः इति तत्र कारिकाद्वयं वायोः परिणामः शब्दः, वायोः परिणतिः शब्दः इति विषये तत्र चर्चां कृत्वा तदनन्तरम् अपरेषां जैनाचार्याणां तत्र तेषां सिद्धान्तानुसारम् अणोः परिणतिः शब्दः। तत्र वैशिकानां मतमपि तदेव अस्ति, एवमेव सांख्यानां मतमपि तद्वदेव अस्ति इति वयम् अणवः सर्वशक्तित्वात् भेदसंसर्गवृत्तयः छायात्मतमः शब्द भावेन परिणाम्यः इति कारिकां वयं दृष्टवन्तः। तस्मिन् विषये पुनः एवमस्ति, परमाणूनां सर्वशक्तित्वम् अस्ति इति भवन्तः उक्तवन्तः। परमाणूनां सर्वशक्तित्वात् इति अणवः सर्वशक्तित्वात् भेदसंसर्गवृत्तयः इति अस्माभिः उक्तम्। तर्हि अत्र विषयः एषः, परमाणूनां सर्वविधशक्ति अस्ति चेत् सर्वशक्तित्वम् अस्ति इति उक्तं, तेन सह तद् नित्यमस्ति इत्यपि उक्तं। नित्यमस्ति इत्यपि उक्तं, परमाणु नित्यमस्ति। तर्हि प्रश्नः एषः, तर्हि यः परमाणुः शब्दरूपेण परिणतः भवेत् तत्तु सदा किमर्थं सर्वदा शब्दरूपेण किमर्थं परिणतः न भवति? यदि स परमाणु शब्दरूपेण परिणतः भवति, कस्मिंश्चित् समये शब्दरूपेण परिणतः भवति। यदा वयं वदामः तदा शब्दरूपेण परिणतः, सर्वदा किमर्थं परिणतः न भवति इति प्रश्नः। सर्वदा किमर्थं न दृश्यते? कारणं परमाणु नित्यमस्ति,
सर्वशक्तित्वमपि अस्ति। तर्हि परमाणु नित्यमस्ति, सर्वशक्तित्वमपि अस्ति चेत् सर्वदा किमर्थं तद् न दृश्यते? तदा किमर्थं परिणो न भवति इति प्रश्नः। सर्वशक्ति अस्ति खलु इति प्रश्नः भवति। तर्हि तस्य विषये इदानीम् आचार्यस्य मतमस्ति। ननु अणूनां नित्यतया सर्वदा सत्त्वात् कुतः न सर्वदा शब्दभावेन परिणामः इति प्रश्नः। ननु अणूनां एकनिमेषः। ननु अणूनां नित्यतया सर्वदा सत्त्वात् कुतः न सर्वदा शब्दभावेन परिणामः? किमर्थं सर्वदा शब्दरूपेण न दृश्यते इति प्रश्नः। तस्य उत्तरमस्ति एतस्य। प्रयत्नेन समीरिताः अभ्राणीव प्रचीयन्ते शब्दाख्याः परमाणवः। शब्दाख्याः परमाणवः। एकनिमेषः। स्वशक्तौ विद्यमानायां प्रयत्नेन समीरिताः अभ्राणीव प्रचीयन्ते शब्दाख्याः परमाणवः। स्वशक्तौ विद्यमानायां प्रयत्नेन समीरिताः अभ्राणी इव प्रचीयन्ते शब्दाख्याः परमाणवः। स्वशक्तौ विद्यमानायां प्रयत्नेन समीरिताः अभ्राणीव प्रचीयन्ते शब्दाख्याः परमाणवः इति तस्य पदच्छेदः। एवमस्ति। तत्र प्रयत्नेन इत्युक्ते कीदृशेन प्रयत्नेन? तत्र प्रयत्नः इति प्रयोगः अस्ति। प्रयत्नेन इत्युक्ते किमर्थं कीदृशः प्रयत्नः? अर्थबोधन इच्छया समुपजातेन प्रयत्नेन इति व्याख्यानम्। अर्थबोधन इच्छया कीदृशप्रयत्नः, किमर्थं प्रयत्नः? अर्थबोधनेन इत्यर्थः। प्रयत्नेन समीरिताः इत्युक्ते प्रेरिताः इत्यर्थः। प्रेरिताः इत्यर्थः। तर्हि प्रयत्नेन प्रेरिताः। कीदृशेन प्रयत्नेन? अर्थबोधन इच्छया समुपजातेन प्रयत्नेन। यदा यस्य कस्यापि तत्र अर्थप्रकाशनाय अथवा अर्थबोधनाय इच्छया उत्तेजिताः शब्दाख्याः परमाणवः
अर्थात ते शब्दपरिमाणपरिणामत्वात् शब्द इत्याख्याताः। तेषां स्वभावः, तेषां परमाणूनां स्वभावः ते शब्दरूपेण परिणताः भवन्ति। ते परमाणवः शब्दरूपेण परिणताः भवन्ति। तेन कारणेन तेषां नाम तादृशानां परमाणूनां शब्द इत्येव उच्यते। तेषां नामानि तेषां नाम शब्द इति। किमर्थं शब्द इति उच्यते? ते शब्दरूपेण परिणताः भवन्ति। ते शब्दरूपेण परिणताः भवन्ति इत्युक्ते इति कृत्वा तेषां परमाणूनां नाम शब्द इति ते शब्दाख्याः इति। शब्दाख्याः इत्युक्ते तन्मात्रारूपाः इत्यर्थः। शब्द इति कथ्यमानाः, शब्द इति कथ्यमानाः। किमर्थं शब्द इति आख्यायते? तस्य उत्तरम् उक्तं शब्दपरिणामत्वात्। ते परमाणवः शब्दरूपेण परिणताः भवन्ति इति कृत्वा तेषां नाम अस्ति शब्द इति। तस्मात् शब्दाख्याः इति। तर्हि प्रयत्नेन अर्थबोधनैच्छया समुपजातेन प्रयत्नेन इत्यर्थः। समीरिताः प्रेरिताः शब्दाख्याः परमाणवः शब्दनामानः परमाणवः। शब्दाख्याः इत्युक्ते शब्दनामानः परमाणवः। शब्दपरिमाणत्वात् शब्द इत्याख्याताः शब्दतन्मात्रारूपा वा परमाणवः किं कुर्वन्ति? तत्र अभ्राणीव, अभ्रः मेघः, अभ्राणी इव, अभ्रम् इति उच्यन्ते। अभ्रम् इत्युक्ते मेघः। अभ्राणी इव, अभ्राणी इत्युक्ते वर्षाकाले मेघपरमाणवः इव। पश्यतु तत्र कथमस्ति। मेघः इत्युक्ते वस्तुतः किमस्ति? अत्यन्तं सूक्ष्म जलकणाः, अत्यन्तं सूक्ष्म जलकणाः भवन्ति मेघः अथवा अभ्रम्। जलकणः भवति तत्र। तादृशदृष्ट्या तद्दृष्टिगोचरः एव न भवति। दृष्टिगोचरः एव न भवति। जलकणाः भवन्ति, अत्यन्तसूक्ष्मं भवन्ति। मेघ इति किमस्ति? मेघ इत्युक्ते जलकणः। तद् वैयक्तिकं वदामः तत्र तद् अत्यन्तसूक्ष्मम् अस्ति इति कृत्वा दृष्टिगोचराः अपि न भवन्ति। वायोः प्रयत्नेन तत्र किं भवन्ति? वायोः प्रयत्नेन ते परमाणवः एकत्र घनीभवन्ति। वायोः किं भवति? वायोः तत्र प्रयत्नः भवति। तत्र वायुः वाति इति कृत्वा एते परमाणवः अथवा एते जलकणाः, परमाणवः इति जलकणाः किं भवन्ति? एकत्रिताः भवन्ति। जलकणाः किम् अन्तरिक्षे भवन्ति। तद् वस्तुतः वायोः प्रयत्नेन एकत्रिताः भवन्ति अथवा घनीभूताः भवन्ति। घनीभूताः भवन्ति चेत् मेघरूपेण वयं द्रष्टुं शक्नुमः। वयं प्रत्येकजलकणं द्रष्टुं शक्नुमः वा? प्रत्येकं जलकणं वयं द्रष्टुं न शक्नुमः। तद् वस्तुतः वायोः प्रयत्नेन यदा एकत्रिताः भवन्ति, घनीभूताः भवन्ति, तदा मेघरूपेण वयं तद् द्रष्टुं शक्नुमः। तदेव अत्र अभ्राणी इव इत्युक्तं। तस्य आशयः एषः। अभ्राणी इत्युक्ते अभ्राणी इव मेघरूप इव, मेघाः इव, अर्थात् सूक्ष्माः जलकणाः घनीभूत मेघरूपेण यदा परिवर्तनं भवति, परिणतं भवति, तादृशम् इत्यर्थः। सूक्ष्मरूपाः जलकणाः घनीभूय मेघरूपं प्राप्नोति, मेघरूपेण परिणतः भवति इव। तद्वत् स्वशक्तौ व्यज्यमानायां प्रचीयन्ते। तत्र शब्दानामपि एवमेव भवन्ति। शब्दाख्याः परमाणवः अपि सूक्ष्मरूपेण तिष्ठन्ति। तद्
स्वशक्तौ विद्यमानायां यत्र स्वशक्ति विद्यमानः अर्थात् यत्र यत्र तस्य किं भवति यदा तस्य विद्यमानत्वम् आवश्यकं भवति विद्यमानायां सत्याम् इत्यर्थः यदा तत्र किं भवति तत्र यदा विद्यमानता यत्र यदा यत्र प्रकटीकरणं करणीयं भवति यत्र अभिव्यञ्जनं करणीयं भवति यस्मिन् समये अभिव्यञ्जनं करणीयं भवति तस्मिन् समये इत्यर्थः तस्मिन् समये किं भवति शब्दरूपेण प्रचीयन्ते शब्दरूपेण एकीभवन्ति ततः पूर्वमपि शब्दतन्मात्राः शब्दपरमाणवः सन्ति एव यत्र घटपटादीनाम् अभिव्यक्तिः करणीया भवति तस्मिन् सन्दर्भे एते परमाणवः किं भवन्ति शब्दरूपेण एकत्रिताः भूत्वा तद्विद्यन्ते इत्यर्थः शब्दाः अपि एवमेवं सूक्ष्मरूपेण तिष्ठन्ति यदा इच्छा भवति अर्थबोधन इच्छा भवति अर्थबोधन इच्छा यत्र भवति तत्र किं भवति अर्थबोधन इच्छया प्रयत्नः भवति अर्थबोधन इच्छया प्रयत्नः भवति चेत् तत्र प्रेरिताः शब्दाख्याः परमाणवः किं भवन्ति स्वशक्तौ विद्यमानायां शक्तौ इत्युक्ते घट शब्दाद्याकार परिणमन शक्तौ सत्याम् अर्थात् ते घट शब्दादि आकारं प्राप्नोति घटशब्दादि आकारं प्राप्नोति पूर्वं तु एवं भिन्नं भिन्नमस्ति घट पट इत्यादि शब्द आकारं प्राप्नोति यदा यदा जलकणाः मेघरूपेण परिणतः भवति इव अत्र किं भवति शब्दाख्याः परमाणवः घटपटादिरूपेण घटपटादि शब्दरूपेण किं भवति विद्यमानायाम् अभ्राणि इव प्रचीयन्ते इत्युक्ते सङ्घीभवन्ति इत्यर्थः प्रचीयन्ते इत्युक्ते सङ्घीभवन्ति एकत्रीभवन्ति इत्यर्थः एकत्रीकरणं भवति तस्य एकत्रीभवन्ति इत्यर्थः तर्हि एवमस्ति तर्हि एकीभाव प्रक्रिया यद्भवति सङ्घीभवन प्रक्रिया यद्भवति तद् वस्तुतः परमाणुनिष्ठं नास्ति तत् परमाणुनिष्ठं नास्ति तत्र किमस्ति तत् प्रयत्नेन भवति तत्तु प्रयत्नेन भवति एकत्रीकरणम् अथवा एतेषां शब्दपरमाणूनां शब्दतन्मात्राणां सङ्घीभवनम् एकत्रीभवनम् इति तु वस्तुतः तत्र तन्निष्ठं नास्ति तत् परमाणुनिष्ठं नास्ति तद् कथं भवति वक्तुः प्रयत्नेन भवति तद् स्वयं तत्र नास्ति परमाणुषु स्वयं शब्दरूपेण एकत्रीकरण सामर्थ्यं नास्ति स्वयं घनीभवन सामर्थ्यं नास्ति वक्ता यदा वक्तुः प्रयत्नाश्रितः भवति सः इत्यर्थः सः वक्तुः प्रयत्नाश्रितः भवति कारणं तदेव प्रयोक्तृयत्नेन संह्रियमाणाः शब्दत्वापत्तियुक्ताः परमाणवः शब्दभावेन प्रश्नः कः आसीत् भवतां प्रश्नः आसीत् वेळ लागेल का फोन कौन है म्यूट करोतु भो म्यूट कृत्वा वार्तां करोतु प्रयोक्तृयत्नेन तत्र पश्यतु अस्माकं प्रश्नः कः आसीत् एते शब्दतन्मात्राः सर्वशक्तिमन्तः तर्हि नित्याः च तर्हि किमर्थं सर्वदा शब्दरूपेण ते न भासन्ते इति प्रश्नः आसीत् प्रश्नः सदा आसीत् किमर्थं सर्वदा शब्दः नास्ति तर्हि तस्य उत्तरमस्ति एतद् अर्थात् एतस्य कथं भवति इति उक्तं यदा प्रयत्नेन
समीरिताः शब्दाख्याः परमाणवः स्वशक्तौ विद्यमानायां प्रचीयन्ते इति उक्तं। तस्य आशयः नाम किमस्ति? तत्र प्रयत्नः आवश्यकः भवति। प्रयत्नेन विना एते परमाणवः किं न भवन्ति? एते परमाणवः न घनीभवन्ति इति आशयः। तस्य एकत्रीकरणाय तेषां परमाणूनाम् एकत्र आगन्तुं घनीभवनाय तत्र किम् आवश्यकं भवति? प्रयत्नः आवश्यकं भवति। कस्य प्रयत्नः आवश्यकः भवति? वक्तुः प्रयत्नः आवश्यकः। वक्ता यदि प्रयत्नं करोति तदा एतद् भवति, अन्यथा तिष्ठति न तिष्ठति इति नास्ति, परन्तु एकत्रीभवनं न भवति इति एतस्य आशयः। तस्मात् तस्य उत्तरं भवति इदानीं किमर्थं सर्वदा शब्दाः न भवन्ति? यदा प्रयत्नः भवति तदा भवति, यदा प्रयत्नः नास्ति वर्तते परन्तु तत्र किं न भवति? एकत्र न भवन्ति, घटपटरूपेण न भवन्ति, भिन्नरूपेण सूक्ष्मरूपेण भवन्ति। तद् यदा प्रयत्नः भवति, प्रयत्न इच्छा भवति, अर्थबोधन इच्छा भवति, तदा घटरूपेण पटरूपेण सर्वं ते शब्दपरमाणवः एकत्रिताः भवन्ति। तर्हि घट इति पट इति शब्दः इति शब्दपरमाणुविषयः इति तेषां मतं। तदेव प्रयोक्तृयत्नेन प्रयोक्ता तस्य यत्नः अत्यन्तापेक्षितः। प्रयोक्तृयत्नेन संह्रियमाणाः एकत्रीकृताः शब्दत्वापत्ति शक्तियुक्ताः परमाणवः। तत्र शब्दत्वापत्ति शक्तिः अस्ति, तत्र शब्दत्वोत्पादन शक्तिः अस्ति। परमाणवः शब्दभावेन शब्दरूपेण परिणमन्ते इति अपरिणामः भवति इति न सर्वदा शब्दभावेन परिणामः इति भावः। तस्मात् सर्वदा तेषां शब्दरूपेण परिणामः न भवति इत्याशयः इति एतस्य आशयः। प्रयत्नेन समीरिताः शब्दाख्याः परमाणवः अभ्राणीव स्वशक्तौ विद्यमानायां शब्दरूपेण इति तत्र नास्ति, शब्दरूपेण इति अस्माभिः तत्र योजनीयं भवति अन्वयपूर्ति। स्वशक्तौ विद्यमानायां शब्दरूपेण इति ब्राकेट् मध्ये करणीयं भवति। प्रचीयन्ते इति उक्तं, प्रचीयन्ते इति तत्र उक्तं। तत्र तावदेव अस्ति, तत्र इतोपि विवरणं करणीयम्। अस्तु, तर्हि तत्र पश्यतु, एकः विषयः अस्ति इतोपि। प्रयत्नेन विना यदा कस्यापि अन्यस्य प्रयत्नेन विना परमाणुनिष्ठप्रयत्नाः न भवन्ति वा इत्यपि एकः प्रश्नः अस्ति। अर्थात् इदानीं शब्द उत्पत्तिनिमित्तं प्रयत्नः आवश्यकः इति उक्तं। प्रयत्नेन विना तु शब्दोत्पत्तिः न भवति। तर्हि सर्वेषां परमाणूनां परमाणुनिष्ठ, एतत्तु वक्तुः अर्थबोधन इच्छा निष्ठा अस्ति। स्वयं परमाणुनिष्ठ प्रयत्नः नास्ति वा? अस्ति, तत्र अस्ति। यदा भवन्तः जानन्ति अग्निपर्वतानां स्फोटः भवति, भूकम्पः भवति, अग्निपर्वतस्य स्फोटः भवति, एतत् सर्वं परमाणुनिष्ठप्रयत्नेन भवति। एतत् सर्वं परमाणुनिष्ठप्रयत्नेन शब्दविषये तत् नास्ति इति अस्ति। शब्दोत्पत्तिविषये तत् नास्ति। शब्दोत्पत्तिविषये किम् आवश्यकं? प्रयत्नः अपेक्षितः। अर्थबोधने केनापि अर्थबोधने इच्छया प्रयत्नं न करोति चेत् घटपटादि शब्दानाम्
उत्पत्तिः न भवति। वयं केवलं तूष्णीम् उपविशामः तर्हि कोऽपि शब्दः न भवति। वयं 9 जनाः वा 10 जनाः वयं स्मः, सर्वे वयं तूष्णीम् उपविशामः, कोऽपि प्रयत्नं न करोति, तर्हि शब्दः एव न भवति। एवं तूष्णीम् उपविशामः वयं, कारणं किमर्थं? तत्र प्रयत्नः अपेक्षितः शब्दोत्पत्तिनिमित्तं। परन्तु यत्र भूकम्पः जायते तत्र पृथिवी तत्त्वमस्ति, पार्थिवं तत्त्वमस्ति, तत्र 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 आवश्यकता नास्ति, तत् स्वयं भवति। भूकम्पः भवति, तत्र कोऽपि गत्वा भूमिं न कम्पयति, स्वयं भवति। अग्निपर्वतस्य विस्फोटः भवति, स्वयं भवति। तत्र कस्यापि प्रयत्नः विशेषतः नास्ति, यदा शब्दस्य विषये इव। भूकम्पस्य कृते केनापि गत्वा तत्र किमपि यदा किमपि वह्निं प्रज्वाल्य यदा वयं दीपावली समये यदा वयं फटाका इति यत् विस्फोटकानाम् उपयोगं कुर्मः, तद्वत् गत्वा तत्र अग्निं स्थापयित्वा धावनीयम् इति किमपि नास्ति। तत्र अग्निपर्वतानां स्फोटने वा भूकम्पे केनापि गत्वा तत्र भूगोलस्य किञ्चित् धक्का इति किमपि करणीयं नास्ति, तत् स्वयमेव भवति। परन्तु घटपटादिशब्दानाम् उत्पत्तिः तथा न भवति, तस्य कृते प्रयत्नः आवश्यकः इति परमाणूनां मध्ये प्रयत्नभेदः अस्ति, तत् ज्ञातव्यम्। अन्यथा भवन्तः मां पृच्छन्ति, ततः पूर्वम् अहमेव उक्तवान्। अस्तु, तर्हि अत्र वयम् अग्रे गच्छामः। इदानीम् एतां कारिकां पठित्वा अग्रे गच्छामः। स्वशक्तौ व्यज्यमानायां स्वशक्तौ व्यज्यमानायां प्रयत्नेन समीरिताः प्रयत्नेन समीरिताः अभ्राणीव प्रचीयन्ते अभ्राणीव प्रचीयन्ते शब्दाख्या परमाणवः। इदानीं तत्र तृतीयं मतम्। शब्दस्य इदानीम् उत्पत्तौ तत्र भिन्नभिन्नमतं तु अस्माभिः दृष्टम्। तदनन्तरं महाभाष्यकृतुक्तं ज्ञानस्य शब्दभावापत्तिम् इदानीं प्रतिपादयति। महाभाष्यकृता उक्तम्। तत्र महाभाष्यकारस्य किं मतमस्ति अस्मिन् विषये इति प्रश्नः। तद्वयम् उक्तवन्तः। तृतीयं सिद्धान्तमतम् इति वयम् उक्तवन्तः। तृतीयं मतं तत्र ज्ञानस्य शब्दभावापत्ति, अर्थात् शब्दरूपेण परिणतिः भवति। ज्ञानं शब्दरूपेण परिणतं भवति इति तृतीयं मतम्। प्रथमं तु वायोः परिणामः इति, द्वितीयं तु अणोः परिणामः इति, तृतीयम् इदानीं कस्य परिणामः? ज्ञानस्य परिणामः इति। तस्मिन् विषये इदानीम् अग्रिमा कारिका। पठामः। ज्ञानं शब्दरूपेण परिणतः भवति इत्यस्मिन् विषये महाभाष्यकारस्य मतम्। अथायमान्तरो ज्ञाता सूक्ष्मवागात्मना स्थितः व्यक्तये स्वस्य रूपस्य शब्दत्वेन विवर्तते। पुनरेकवारम्। अथायमान्तरो ज्ञाता सूक्ष्मवागात्मना स्थितः व्यक्तये स्वस्य रूपस्य शब्दत्वेन विवर्तते। तत्र पश्यामः। अथ
अयम् अन्तरः आन्तरः अथ अयम् आन्तरः ज्ञाता सूक्ष्मवागात्मना स्थितः व्यक्तये स्वस्य रूपस्य शब्दत्वेन विवर्तते। अथ अयम् आन्तर्ज्ञाता सूक्ष्मवागात्मना स्थितः व्यक्तये स्वस्य रूपस्य शब्दत्वेन विवर्तते इति तस्य पदच्छेदः। एवमस्ति ज्ञाता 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 इति तत्र वस्तुतः ज्ञाता इति शब्दः अंधःकरणम् इत्यर्थे प्रयुक्तः अस्ति। ज्ञाता इति वृत्तिविशिष्टम् अंतःकरणम् इत्यर्थः। ज्ञाता कीदृशः ज्ञाता? आन्तरः ज्ञाता। आन्तरः ज्ञाता इति उक्तम्। आन्तरः ज्ञाता इत्युक्ते अन्तर्यामी इत्यर्थः। आन्तरः ज्ञाता इत्युक्ते आन्तरः इत्युक्ते अन्तर्यामी। अन्तरः नाम अन्तर्यामी अंतःकरणं ज्ञाता ज्ञाता शब्दत्वेन विवर्तते। शब्दत्वेन विवर्तते। अंतःकरणमेव किं भवति? अंतरज्ञाता इति। अंतरज्ञाता इति वृत्तिविशिष्टम् अंतःकरणम् अस्ति। वृत्तिविशिष्टम् अस्ति। वृत्ति अस्ति, वृत्तिविशिष्टम् अस्ति। तेन कारणेन अंतःकरणं नाम ज्ञानमेव अस्ति। अंतःकरणं नाम ज्ञानम्। अत्यंत सूक्ष्म रूपेण अत्यंत सूक्ष्म शब्द रूपेण तद अंतःकरणं हृद्देशे वर्तते। हृद्देशे वर्तते। वयं कदाचित् वदामः मम अंतःकरणम् एवं कथयति। सामान्यतः वयं वदामः मम अंतःकरणम् एवं कथयति। कथयति इति किं कथयति? भवान् कथयति अंतःकरणं किं कथयति? तर्हि तस्य आशयः तत्र अत्यंत सूक्ष्म रूपेण तत्र किमस्ति? तत् ज्ञानमेव अस्ति। अंतःकरणं नाम वृत्तिविशिष्टम्। अंतःकरणं नाम ज्ञानमेव अस्ति। ज्ञाता इति अंतःकरणं नाम सूक्ष्म रूपेण हृद्देशे वर्तते। एतद् सूक्ष्मं ज्ञानं शब्दरूपेण विवर्तते। विवर्तते इति उक्तम्। विवर्तते इत्युक्ते अहं पूर्वमेव उक्तवान् अत्र विवर्तते इति शब्दस्य प्रयोगः कृतः। विवर्तते इत्युक्ते कः अर्थः अस्ति? अत्र पश्यामः, परिणतः भवति इत्यर्थः। विवर्तते इति अत्र परिणतः भवति इत्यर्थः। शब्दरूपेण परिणतः भवति इत्यर्थः। पश्यतु, अहं मम आरम्भव्याख्यानेषु अहमेकं विषयम् उक्तवान् आसम्। विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति यथा चर्चा जाता तदा अहम् उक्तवान् आचार्यः तत्र विवर्तस्य परिणामः इत्यर्थेपि प्रयुज्यते इति कुत्रचित् अस्ति इति अहम् उक्तवान्। विवर्तः वस्तुतः परिणामः एतयोः मध्ये भेदः अस्ति। विवर्तः नाम एक अवस्थायाः अन्य अपस्थान्तरं प्राप्य पुनरागन्तुं शक्नोति चेत् विवर्तः भवति। परिणामः नाम अवस्थाभेदं प्राप्य पुनः पूर्वतन अवस्थां प्राप्तुं न शक्नोति इति तत्र परिणामः भवति। अहम् एतद् विवृतवान्। यदा दुग्धं दधिरूपेण परिणामः भवति, पुनः दधि दुग्धरूपेण परिणामः न भवति। सर्पः रज्जुरूपेण परिवर्तितः भवति, अनन्तरं तद् प्रकाशायन अनन्तरं सर्पः रज्जुरूपेण अपि परिवर्तते। सत्यं न? रज्जौ सर्पः भवति, तदनन्तरं यदा प्रकाशे सति
तत् पुनः रज्जुः भवति, पुनः रज्जुः भवति, सः विवर्तः। परिणामः नाम दुग्धस्य दधिभवनं परिणामः, पुनः दधि दुग्धरूपेण न परिवर्तितः भवति। परन्तु आचार्यः भर्तृहरिः वस्तुतः विवर्तः इत्यर्थे परिणामशब्दस्यापि प्रयोगं कृतवान् अस्ति। शब्दः परिणामः, वयं पूर्वमेव उक्तवान्, तत्र विवर्तः अस्ति इति आरम्भे एव अस्माभिः उक्तम्। एतत् पूर्णं विवर्तते, भासते, एतत् सर्वं सत्यं नास्ति, भासते, विवर्तते अर्थभावेन इति वयम् उक्तवन्तः। अनादि निधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति अस्माभिः पूर्वमेव उक्तमस्ति। परन्तु अस्यां कारिकायां तत्र पश्यतु, विवर्तते इति शब्दः परिणमते इत्यर्थे प्रयुज्यते अस्यां कारिकायाम् इति वैशिष्ट्यम्। एनिवे भवतु, नाम तत्र चिन्ता नास्ति, केवलं पुनस्मारणाय तदुक्तवान्। तर्हि किमस्ति? आन्तरः ज्ञाता। कीदृशः ज्ञाता? सूक्ष्मवागात्मना स्थितः आन्तरः ज्ञाता। अदृश्य रूपेण वाक्शक्ति रूपेण वर्तते, तदेव सूक्ष्मवागात्मना स्थितः इति उक्तम्। सूक्ष्मवागात्मना स्थितः, सूक्ष्मरूपेण हृद्देशे तिष्ठति इति अहम् उक्तवान्। सूक्ष्मवाक् रूपेण अन्तः तिष्ठति। तर्हि तत्र पश्यतु, सूक्ष्मवागात्मना, सूक्ष्मवाक् स्वरूपेण, अत्यंत सूक्ष्मरूपेण स्थितः आन्तरः ज्ञाता शब्दत्वेन विवर्तते इति उक्तम्। शब्दत्वेन परिणतः भवति इत्यर्थः। कदा किं निमित्तं? स्वस्य रूपस्य व्यक्तये, स्वस्य रूपस्य व्यक्तये इति उक्तम्। स्वरूपप्रकाशनाय, स्वस्य रूपस्य प्रकाशनाय घटरूपेण तज्ज्ञानं भवति, घटज्ञानं भवति, पटज्ञानं भवति। तत् किं भवति? स्वज्ञानस्य स्वरूपप्रकाशनाय शब्दरूपेण परिणतः भवति। तत्र घटज्ञानमस्ति, पटज्ञानमस्ति अन्तः, परन्तु तस्य प्रकाशनं करणीयं चेत् तत् ज्ञानं किं भवति? शब्दरूपेण परिणतः भवति। तस्मात् कदा परिणतः भवति? कदा विवर्तते? स्वस्य रूपस्य व्यक्तये, स्वस्य रूपस्य व्यक्तये इति उक्तम्। स्वस्य रूपस्य इति किं भवति? तत्र अर्थबोधन इच्छा विशिष्टस्य स्वस्य व्यक्तये, प्रकाशाय। व्यक्तये इत्युक्ते प्रकाशाय, श्रोतृबोधाय इत्यर्थः। मम मनसि अस्ति, मम मनसि ज्ञानमस्ति, परन्तु यदि श्रोता भवति, तस्य बोधनम् अहं कथं करिष्ये इति विषयः न अहं जानामि। यदा मम किं वक्तव्यम् इति अहं जानामि, इदानीं घटम् आनेतव्यम् इति करणीयमस्ति, घटः अपेक्षितः, घटमानयतु इति अहं जानामि, इदानीं करणीयमस्ति तत्। परन्तु यावत्पर्यन्तं तद् आनयनं कदा पर्यन्तं भवति? यदा अहं श्रोता भवति तं बोधयामि चेत् तद् आनयति, अन्यथा न भवति। श्रोतृबोधन इच्छया किं भवति? श्रोतृबोधन इच्छया प्रयत्नः भवति। तस्मिन् सन्दर्भे किं भवति? प्रकाशनाय, श्रोतृबोधन इच्छया प्रकाशनाय किं भवति? शब्दरूपेण विवर्तते इत्यर्थः। इति ज्ञानमेव वस्तुतः शब्दरूपेण परिणतः भवति इति तस्य आशयः। तत्र पश्यतु, तत्रापि अस्ति, वयं तस्मिन् विषये वयम् अग्रेपि चर्चां कुर्मः। तद् भवति पाणिनीयशिक्षायां, तत् ह्यः अपि अहम् उक्तवान्, तदग्रेपि चर्चाविषयः भवति। आत्मा बुद्ध्या समेत्यर्थान् मनो युङ्क्ते विवक्षया मनः कायाग्निमाहन्ति
इति तत्र अस्ति। तद् अग्रे अग्रे तस्मिन् विषये चर्चा अस्ति। अग्रे तस्मिन् विषये चर्चा तु अस्ति एव। तस्मादेव अहम् इदानीं तदा यदा समयः भवति तदा अहं सूचयामि। एताः सर्वाः कारिकाः स्मर्तव्याः। आत्मा बुद्ध्या समेत्यर्थान् मनोयुक्ते विवक्षया मनः कायाग्निमाहन्ति स तु स्पर्शयति स प्रेरयति मारुतम् इति अस्ति। स प्रेरयति मारुतम् सोदीर्णो मूर्धनि अभिहतो वक्रमापाद्य मारुतः वर्णाञ्जनयते इति अस्ति पाणिनीयशिक्षा। भिन्न सर्वशिक्षाग्रन्थेषु तदेव अस्ति। अस्तु नाम इदानीं वयम् एतं श्लोकमत्र समापयामः। तर्हि पूर्ण अन्वयः सूक्ष्मवागात्मना स्थितः आन्तरः ज्ञाता स्वस्य रूपस्य व्यक्तये शब्दत्वेन विवर्तते इति तस्य कारिकायाः। पठामः। अथायमान्तरो ज्ञाता अथायमान्तरो ज्ञाता सूक्ष्मवागात्मना स्थितः सूक्ष्मवागात्मना स्थितः व्यक्तये स्वस्य रूपस्य व्यक्तये स्वस्य रूपस्य शब्दत्वेन विवर्तते। शब्दत्वेन विवर्तते। अग्रिमः विषयः। इदानीम् एषः विषयः अत्र समाप्तः। अहम् उक्तवान् तत्र मतत्रयम् उपस्थापितं, तेषां विषये विवरणमपि जातम्। इदानीम् अग्रिमः विषयः अस्ति अस्माकं चर्चायाः। इदानीं कारिका तत्र कियत्पर्यन्तम् अभवत्? 12,100 इति पर्यन्तम् अभवत्। अग्रिमकारिका 13,100तः आरभ्य 17,100 पर्यन्तम्। 13,100 17,100 पर्यन्तं ज्ञानं शब्दरूपेण परिणतः भवति इति उक्तं खलु। तस्य क्रमविषये प्रतिपादयति। शब्दस्य परिणामे क्रमः, शब्दस्य परिणामे शब्दरूपेण परिणामे क्रमः इति अस्ति। ज्ञानं शब्दरूपेण परिणमते विवर्तते इति उक्तम्। तर्हि तस्य क्रमः कः, कथं भवति इति विषयः। तत्र ज्ञानं शब्दरूपेण कथं परिणमते, तत्रापि मतान्तरमस्ति, भिन्नभिन्नं मतमस्ति। तादृशविषयाः इदानीं पञ्चकारिकासु चर्च्यन्ते। पञ्चश्लोकाः सन्ति। एतेषु पञ्चश्लोकेषु इमं विषयमधिकृत्य चर्चा भवति। तदा वयम् इतोपि एकां कारिकां पश्यामः। तत्र प्रथमा कारिका इदानीं ज्ञाता शब्दत्वेन विवर्तते इत्युक्तं। तर्हि सूक्ष्मं ज्ञानं कथं स्थूलवाग्रूपेण बोधविषयः भवति इति अवतारिका एतस्य। सूक्ष्मं ज्ञानं कथं ज्ञानस्य स्थूलशब्दभावापत्तौ क्रममाह इति अवतारिका। ज्ञानस्य स्थूलशब्दभावः भवति इति उक्तम्। कथं भवति? कारण ज्ञानं तु सूक्ष्ममस्ति। ज्ञानं तु सूक्ष्ममस्ति। ज्ञानं सूक्ष्ममस्ति चेत् स्थूल वाग्रूपेण कथं तत् परिवर्तते इति प्रश्नः। बोधविषयः कथं भवति इति प्रश्नः।
तस्मिन् विषये कारिकां पश्यामः। समनोभावमापद्य पठामः। समनोभावमापद्य समनोभावमापद्य तेजसा पाकमागतः तेजसा तेजसा पाकमागतः पाकमागतः वायुमाविशदि प्राणम् वायुमाविशति प्राणम् प्राणम् अथासौ समुदीर्यते। अथासौ समुदीर्यते। यते पुनरेकवारम्। समनोभावमापद्य समनोभावमापद्य भावमापद्य तेजसा पाकमागतः तेजसा पाकमागतः वायुमाविशदि प्राणम् वायुमाविशति प्राणम् अथासौ समुदीर्यते। अथासौ समुदीर्यते। आत्मा बुद्ध्या समेत्यार्थानिति आत्मा बुद्ध्या समेत्यार्थानिति तत्र अस्ति। तादृशमेव अत्रापि तद् अत्र अस्य कारिकायां यदा वयम् आत्मा बुद्ध्या समेत्यार्थान् तत्र मनोयुङ्क्ते विवक्षया मनकायाग्निमाहन्ति स प्रेरयति मारुतम् इति अस्ति। तत्र तादृशमेव एकः क्रमः अत्र कथं शब्दरूपेण परिणतः भवति ज्ञानम् इति भवति। सः इति ज्ञाता। ज्ञाता इत्युक्ते वयं ज्ञानम् अन्तःकरणम् इत्येव उक्तवन्तः। सः इत्युक्ते हृदयान्तर्भागे वर्तमानः ज्ञाता। तद्वृत्तिविशिष्टमस्ति इति कृत्वा ज्ञानम् इत्येव वयं पूर्वम् उक्तवन्तः। इत्युक्ते ज्ञानमेव सः समुदीर्यते। समुदीर्यते इत्युक्ते किमस्ति? समुदीर्यते इत्युक्ते तस्य आशयः कः? समुदीर्यते इत्युक्ते ऊर्ध्वं गमनाय प्रेर्यते इत्यर्थः। प्रेरितः भवति, प्रेर्यते सः ऊर्ध्वं गमनाय प्रेर्यते। सः ज्ञाता समुदीर्यते अर्थात् ऊर्ध्वं गमनाय प्रेर्यते इति उक्तम्। कथम् इति वदति। किमर्थं तद्भवति इति भवति। सः ज्ञाता तत्र एकः शब्दः योजनीयः अस्माभिः। अर्थबोधन इच्छया इति। अर्थबोधन इच्छया मनोभावम् आपद्य पाकम् आगतः प्राणं वायुम् आविशति अथ असौ प्राणः समुदीर्यते इति अन्वयः भवति। तर्हि सः ज्ञाता अर्थबोधन इच्छया। किमर्थम् एषा प्रक्रिया भवति? तस्य स्पष्टम्। अर्थबोधन इच्छया। यदा अर्थबोधनस्य इच्छा भवति तदा अर्थबोधने इच्छावान् मनः भूत्वा तत्र किं भवति? मनोभावम् आपद्यते। प्रथमम् अन्तःकरणं मनोरूपं प्राप्नोति। मनोरूपं प्राप्य तदनन्तरं किं भवति? एवं पाकम् आगतः सन्। एवम् इति अस्माभिः अन्वेतव्यं, स्वीकरणीयं। सन् इति अस्वीकरणीयं। सः अर्थबोधन इच्छया मनोभावम् आपद्यते। कारण अस्माकं मनसि विचारः भवति, मनोरूपेण परिवर्तते, मनोरूपं प्राप्नोति। तदेव मनोरूपं प्राप्य आपद्य एवं परिपाकः भवति तस्य विचारस्य, तस्य परिपाकः भवति ज्ञानस्य।
ज्ञानस्य परिपाकः भवति अन्तः। किं वक्तव्यं, कथं, किं प्रकाशितव्यम् इति सर्वं परिपाकः तत्र अन्तः भवति। परिपाकः भवति अन्तः। सः किं करोति, परिपाकः यदा भवति सः किं करोति, प्राणवायुं प्रविशति। तत् ज्ञानं मनोरूपं प्राप्य किं भवति, प्राणवायुः अस्ति, तत् प्राणं वायुम् आविशति, आविशति इत्युक्ते प्रविशति इत्यर्थः। तर्हि ज्ञानं प्राणवायुं प्रविशति, कथं, मनोभावम् आपद्य। मनोरूपत्वं सूक्ष्मरूपेण मनोभावम् आपद्य सः ज्ञाता मनोभावम् आपद्य परिपाकः भूत्वा, परिपक्वः भूत्वा किं करोति, प्राणं वायुम् आविशति, प्राणवायुं प्रविशति। प्राणवायुं प्रविशति इत्युक्ते तत्र तेजसा, तत्र उक्तं प्राणं वायुम् आविशति, मनोभावम् आपद्यते तेजसा सह। स ज्ञाता मनोभावम् आपद्य तेजसा, तेजसा इत्युक्ते जठराग्निना, जठराग्निना पाकमागतः। दाहं विलक्षण तेजसंयोगं तत्र तत्र विषयावग्रह सामर्थ्य ख्यापकम् इति वदति। विषयावग्रह सामर्थ्य ख्यापकम् अर्थात् अपरः व्यक्तिविशेषः पुरतः भवति, सः यत्किमपि वयं वदामः तस्य विषयस्य अवग्रहणं भवति इति सामर्थ्यं प्राप्य तत्सामर्थ्यमेव पाकमागतः इति उच्यते। पाकमागतः इति तेजसा पाकमागतः। ज्ञानस्य मनोभावं प्राप्य पुनः जठराग्निना तस्य किं भवति, जठराग्निना परिपाकः भवति। तादृश परिपाकमागतः सः ज्ञाता किं भवति, प्राणं वायुम् आविशति। एतावत् प्रोसेस् भवति, एकवारं वयं वदामः तर्हि कियत् प्रोसेस् अन्तः भवति इति पश्यतु। स प्राणवायुं प्रविशति, अथ असौ प्राणः, स प्राणः किं भवति, समुदीर्यते, स वायुः उपरि आयाति, वायुः उपरि आयाति। स वायुः पुनः बहिरागत्य तत्र किं भवति, तत्र तत्र किं भवति, तत्र कण्ठतालुवादि स्थानेषु अभिघातः भूत्वा वर्णरूपेण शब्दरूपेण परिणतः भवति। वायुः एवं निर्माति अन्तः। ज्ञानं मनोरूपम् आपद्यते, जठराग्निना सह परिपाकः भवति, परिपाको भूत्वा प्राणं वायुम् आविशति सः तत् ज्ञानं अथवा सः ज्ञाता। तत् किं करोति, स प्राणवायुः किं भवति, अतः असौ प्राणः समुदीर्यते, उपरि उपरि आगच्छति। समुदीर्यते इत्युक्ते ऊर्ध्वम् आगमनाय प्रेर्यते इत्यर्थः। तदनन्तरं शब्दरूपेण तस्य परिणामः भवति। तस्मिन् विषये अग्रिमकारिकायां तत्र विवरणं भवति। एतत् उपरि आगच्छति इति तावत्पर्यन्तं वक्तव्यं। तत् पुनः शब्दरूपेण बहिरायाति इत्यर्थः। शब्दरूपेण बहिरागच्छति। यदा तत्र वदति, तत्र मनो यदा तत्र किं वदामः वयं, तत्र पाणिनीयशिक्षायां वयं जानीमः, आत्मा बुद्ध्या समेत्यर्थान् मनोयुक्ते विवक्षया मनः कायाग्निमाहन्ति। पश्यतु, मनः कायाग्निमायन्ति। मनः नाम मनोरूपं, तत् कायाग्निं जठराग्निम् आहन्ति। सः प्रेरयति मारुतं, तद् वायुं प्रेरयति। अन्तः यः वायुः भवति, प्राणवायुः भवति, तं प्रेरयति। भवन्तः जानन्ति, यदा यदा तेजसः उत्पत्ति, तेजसा किं भवति, वायुः भवत्येव। तेजसः वायुः भवति, तदेवमेव उपरि उपरि प्रेरयति। भवन्तः गृहे पाकं करोति चेत् तेजसंयोगः भवति। यदा तण्डुलादिकं यदा करोति, पाकं करोति, प्रेशर् कुकर् अन्तः किं भवति इति भवन्तः न जानन्ति। परन्तु सामान्यतः मुक्तचुल्लिकायां भवन्तः ओदनादिकं पाकं कुर्वन्ति, तर्हि तत्र पाकं कृत्वा एकः ढक्कन् तस्य उपरि स्थापयति,
तर्हि तेजसंयोगेन अन्तः किं भवति? ततः वायुः भवति। स वायुः उपरि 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 आगत्य भवतां पात्रस्य उपरि यद् पिधानमस्ति, ढक्कणस्ति, तद् निर्गच्छति ततः। तर्हि वायुः भवति इति। अग्निसंयोगेन वायुः उपरि उपरि आगन्तुं प्रेरितः भवति इति तु शास्त्रमस्ति, वैज्ञानिकमस्ति। तद् वयं प्रतिदिनं वयं कुत्र पश्यामः? महानसेन द्रष्टुं शक्नुमः। अत्र तु जठराग्निः अस्ति। तर्हि जठराग्नि वायुं प्रेरयति। स वायुं प्रेरयति चेत् तत् किं भवति? अत्र कण्ठः भवति, तालु भवति, मूर्धा भवति। एतादृशस्थानेषु तस्य अपघातः भवति, संयोगविभागः भवति। संयोगविभागः भूत्वा तद् एवम् एक ट्यून् मध्ये बहिरागच्छति। यदा वयं वेणुनादं कुर्मः, वेणुं वादयामः, तत्र किमस्ति? तत्र वायुः एक एव, वायुः तत्र एक एव भवति खलु। परन्तु तत्र गानं कथं भवति? वेणुगानं कथं भवति? तद् सुषिरस्य संयोगविभागाभ्यां। तत्र अङ्गुलीनां संयोगविभागेन तत्र किं भवति? ततः भिन्नभिन्नस्वराः उत्पद्यन्ते। अस्माकं कण्ठे तु कण्ठ, तालु, मूर्धा, दन्त, तत्र ओष्ठ इत्यादीनां तत्र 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 तस्य अभिघातेन शब्दरूपेण परिणतः भवति। सः वायुः तदा शब्दरूपेण परिणतः भवति। तदेव तत्र वयं तत्र मारुतस्तु उरसि चरन् मन्त्रं जनयति स्वरं प्रातः सवनयोगं तत् शब्दो गायत्रमाश्रितम् इति पाणिनीयशिक्षा। पाणिनीयशिक्षायामस्ति। भवन्तः पाणिनीयशिक्षाग्रन्थः गृहे अस्ति चेत् एकवारं तत्र आरम्भश्लोकान् पश्यतु, तदा अवगन्तुं शक्यते। अस्तु, इदानीम् अस्मिन् विषये तावदेव वक्तव्यमस्ति। तत्र इदानीं तर्हि एकवारम् अन्वयं वदामि। सः अर्थबोधन इच्छया मनोभावम् आपद्य एवं पाकमागतः सन् प्राणं वायुम् आविशति, अथ असौ प्राणः समुदीर्यते इति अस्ति। पठामः एकवारम्। समनोभावमापद्य तेजसा पाकमागतः वायुमाविशति प्राणम् अथासौ समुदीर्यते।